भजन मंत्र एवं स्तोत्रम सुनने के लिए अभी सब्सक्राइब करें हमारे YouTube चैनल द स्पिरिचुअल इंस्पायर को और बेल आइकन पर क्लिक करना बिल्कुल भी ना भूलें। अतुलित बलधामं हेमशैलाभदेहं धनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। गोष्पदीकृतवारिशं मस्कीकृतराक्षसं रामायणं महामाला रत्नं वन्दे नीलात्मजम् अंजनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं महाकाव्यकर्णाम्भोधि मन्थमानसमन्दरं कवयन्तं रामकीर्ताय हनुमन्तमुपास्महे। उल्लग्नविन्धो सलिलं सलिलं यः शोकवहनी जनकात्मजायाः आदाय तैनेव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरूपमूलवासिनं भावयामि पवमानन्दनन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतिमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अतुलितबलधामं हेमशैलाभदेहं धनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। गोष्पदीकृतवारिशं मस्कीकृतराक्षसं रामायणं महामाला रत्नं वन्दे नीलात्मजम् अंजनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं महाकाव्यकर्णाम्भोधि मन्थमानसमन्दरं कवयन्तं रामकीर्ताय हनुमन्तमुपास्महे। उल्लग्नविन्धो सलिलं सलिलं यः शोकवहनी जनकात्मजायाः
आदाय तैनेव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरूपमूलवासिनं भावयामि पवमानन्दनन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतिमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अतुलितबलधामं हेमशैलाभदेहं धनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि गोष्पदीकृतवारिशं मस्कीकृतराक्षसं रामायणं महामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् महाकाव्यकर्णाम्भोधि मन्थमानसमन्दरं कवयन्तं रामकीर्ताय हनुमन्तमुपास्महे उल्लग्नविन्धो सलिलं सलिलं यः शोकवहनी जनकात्मजायाः आदाय तैनेव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरूपमूलवासिनं भावयामि पवमानन्दनन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतिमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अतुलितबलधामं हेमशैलाभदेहं धनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं
वातजातं नमामि गोष्पदीकृतवारिशं मस्कीकृतराक्षसं रामायणं महामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् महाकाव्यकर्णाम्भोधि मन्थमानसमन्दरम् कवयन्तं रामकीर्ताय हनुमन्तमुपास्महे उल्लग्नविन्धो सलिलं सलिलं यः शोकवहनी जनकात्मजायाः आदाय तैनेव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरूपमूलवासिनं भावयामि पवमानन्दनन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतिमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अतुलितबलधामं हेमशैलाभदेहं धनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि गोष्पदीकृतवारिशं मस्कीकृतराक्षसं रामायणं महामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् महाकाव्यकर्णाम्भोधि मन्थमानसमन्दरं कवयन्तं रामकीर्ताय हनुमन्तमुपास्महे उल्लग्नविन्धो सलिलं सलिलं यः शोकवहनी जनकात्मजायाः आदाय तैनेव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि आञ्जनेयमतिपाटलाननं
काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरूपमूलवासिनम् भावयामि पवमानन्दनन्दनम् यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृतिमस्तकाञ्जलिम् बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् अतुलितबलधामम् हेमशैलाभदेहम् धनुजवनकृशानुं ज्ञानिनामाग्रगण्यम् सकलगुणनिधानं वानराणामधीशम् रघुपतिप्रियभक्तं वातजातं नमामि गोष्पदीकृतवारिशं मस्कीकृतराक्षसं रामायणं महामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् महाकाव्यकरणाम्भोधि मन्थमानसमन्दरम् कवयन्तं रामकीर्ताय हनुमन्तमुपास्महे उल्लग्नविन्धो सलिलं सलिलं यः शोकवहनी जनकात्मजायाः आदाय तैनेव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरूपमूलवासिनम् भावयामि पवमानन्दनन्दनम् यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृतिमस्तकाञ्जलिम् बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् अतुलितबलधामम् हेमशैलाभदेहम् धनुजवनकृशानुं ज्ञानिनामाग्रगण्यम् सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि गोष्पदीकृतवारिशं मस्कीकृतराक्षसं रामायणं महामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्
महाकाव्यकरणाम्भोधि मन्थमानसमन्दरम् कवयन्तं रामकीर्ताय हनुमन्तमुपास्महे। उल्लग्नविन्धो सलिलं सलिलं यः शोकवहनी जनकात्मजायाः आदाय तैनेव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरूपमूलवासिनं भावयामि पवमानन्दनन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतिमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अतुलितबलधामं हेमशैलाभदेहं धनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। गोष्पदीकृतवारिशं मस्कीकृतराक्षसं रामायणं महामाला रत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। महाकाव्यकरणाम्भोधि मन्थमानसमन्दरं कवयन्तं रामकीर्ताय हनुमन्तमुपास्महे। उल्लग्नविन्धो सलिलं सलिलं यः शोकवहनी जनकात्मजायाः आदाय तैनेव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरूपमूलवासिनं भावयामि पवमानन्दनन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतिमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्।
अतुलित बलधामं हेमशैलाभदेहं धनुजवन्कृशानुं ज्ञानिनामाग्रगण्यम् सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि गोष्पदीकृतवारिशं मस्कीकृतराक्षसं रामायणं महामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् महाकाव्यकर्णाम्भोधि मन्थमानसमन्दरं कवयन्तं रामकीर्ताय हनुमन्तमुपास्महे उल्लग्नविन्धो सलिलं सलिलं यः शोकवहनी जनकात्मजायाः आदाय तैनेव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरूपमूलवासिनं भावयामि पवमानन्दनन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतिमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अतुलितबलधामं हेमशैलाभदेहं धनुजवन्कृशानुं ज्ञानिनामाग्रगण्यम् सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि गोष्पदीकृतवारिशं मस्कीकृतराक्षसं रामायणं महामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् महाकाव्यकर्णाम्भोधि मन्थमानसमन्दरं कवयन्तं रामकीर्ताय हनुमन्तमुपास्महे उल्लग्नविन्धो सलिलं सलिलं यः शोकवहनी जनकात्मजायाः आदाय तैनेव ददाह लङ्का
नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरूपमूलवासिनं भावयामि पवमानन्दनन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतिमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अतुलितबलधामं हेमशैलाभदेहं धनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। गोष्पदीकृतवारिशं मस्कीकृतराक्षसं रामायणं महामाला रत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। महाकाव्यकरणाम्भोधि मन्थमानसमन्दरं कवयन्तं रामकीर्ताय हनुमन्तमुपास्महे। उल्लग्नविन्धो सलिलं सलिलं यः शोकवहनी जनकात्मजायाः आदाय तैनेव ददाह लङ्का। नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरूपमूलवासिनं भावयामि पवमानन्दनन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतिमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्।